प्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठनरशार्दूला कर्तव्यं दैवमाह्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठनरशार्दूला कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। मातः समस्तजगतां मधुकैलभारेर्वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनः श्रुतजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतः प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे अत्र्यादिसप्तऋषयः समुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयतुं प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननां जभवषण्मुखवासवाद्याः त्रैविक्रमादचरितं विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। येषत्प्रफुल्लसरसेरुहनारिकेलभोगद्रुमादिसुमनोहरपालिकानाम् आवादिमन्दमनिलस्तः दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथकेलशुकाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्द्रे प्रकर्षमधरस्वनया विपञ्च्या गायत्यनन्दचरितं तव नारदोऽपि भाषा समग्रमसुहृत्करचाररम्यम् शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावले च मकरन्दरसानुविद्धशृङ्गारगीतनिनदै सहसेवनाय निर्यात्युपान्तसरसे कमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम्। योषाघनेन वरदध्रिविमध्यमाने घोषालयेष दधिमन्थनतीव्रघोषाः रोषात्कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पद्मेशमित्रशतपद्रगदालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरे निनादमिव बिभ्रतीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करणिकाप्लवनिर्मलाङ्गाः श्रेयोऽर्थिनो हरविरिञ्जनन्दनाद्याः द्वारे वसन्ति परमेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैल। गरुडाजलवेङ्कटाद्रिनाराजनाद्रिवृषभाद्रिवृषाद्रिमुख्या आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेषु वृषानुधर्मरक्षोऽम्बुनाथपमानधनाधिनाथाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। ध्यानेषु देविहगराजमृगाधिराजनागाधिराजगजराजहयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमपथवाक्पथिकाव्यसौरिस्मर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूरिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां सृजन्तः मर्त्या मनुष्यभुवने मदिमासृजन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवाधिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्दगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते वा वैकुण्ठमाधव जनार्दनचक्रपाणे श्रीवत्सचिह्नशरणागतपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुजाम्बुरुहगुड्मनलोलदृष्टे कल्याणनिर्मलगुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठगोलनृसिंहवर्णिन् स्वामिन् परस्पथतपोधनरामचन्द्र शेषां शरामयधुनन्दनकल्किरोप श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गघनसारसुगन्धितीर्थं दिव्यं वियत्सरति हेमखडेषु पूर्णम् धृत्वाद्यवैदिकशिखामनयप्रहृष्टाः पदे तव सुप्रभातम्। भास्वानुदे दिविगजानि सरोरुहानि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवाः सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयस्फुरवरास्तमहर्षयस्ते सन्दस्त्वनन्दनमुखास्त्वधयोगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुद्धरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य। श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। कमलाकुचोजुगसङ्गमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स च धर्मखषण्मखपञ्चमुखप्रमुखाखिलदैवतमौलिमने शरणागतवत्सलसारणिधे परिपालय मां वृषशैलपते। अतिवेलदया तव दुर्वृषहैरनवेलकृतैरपराधशतैः भरितं वरितं वृषशैलपदे वनया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमदे जनताभिमताधिगतानरतात् परदेवतया गदितान्निगमै कमलादयितान्न परं कलये। कलवेणुरवावशगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिबलल्लविकाभिमतात् सुगदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया गमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीजरराजतमो मिहिरं महनीयमहं रघुराममजे। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघचरम् अपहाय रघोद्वहमन्यमहं न कथञ्जन कञ्जन जातु भजे। विना वेङ्कटेशं ननाथो ननाथस्तदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदां भोजयुग्मः प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधेरुत सर्वलोक सर्वज्ञशक्तनतवत्सल सर्वदेशिन् स्वामिन् सुशीलसुलभा श्रितपारिजातश्री वेङ्कटेशचरणौ शरणं प्रपद्ये। आनो पुरार्पितसुजातसुगन्धिपुष्पसौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवने विनवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्ररागसौरभ्य निर्भरसरोरुहसाम्यवार्ताम् सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरहकल्पकशङ्खचक्रैः भव्यैरलङ्कृतदलोपरतत्त्वजह्नैः श्रीवेङ्कटेशचरणौ शरणं। संवाहने विसपदे कान्ताववाङ्मनसगोचरसौ कुमार्य श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमहे तदनुरूपनिजानुभावनीलावल्लभानाम् आरुण्यसङ्क्रमणतः किल सान्द्रराग श्रीवेङ्कटेशचरणौ किरीटकोटिप्रत्युक्तदीप्तनवरत्नमहाप्रलोहैः नीराजनाविधिमुदारमुपादधानो श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोः पदे परमयत्युदितप्रशंसो यो मध्वमुत्सयति भोग्यतयाप्युपात्तो भवानितलप्रतिष्ठो श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यो दर्शितो स्वचरणौ शरणं व्रजेति। भूयो विमह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मन्मार्ध्निकालयफने विकटाटवेषु श्रीवेङ्कटाद्रिशिखरे शिरसि स्तुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानहर्षदवनीतलकीर्णपुष्प श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविवशिशोर्वृतायमानौ प्राप्त परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयात् प्रदृगञ्जलेन सौम्योपयन्द्रमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीशस्त्रिया घटिकयात्मदवाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं स्याङ्गिङ्करो वृषगिरीश न जातु मह्यं श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रजे मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दजितात्मने अन्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिन्यास्तरङ्गैरिव शीतलैः अपाङ्गैः विश्वं वेङ्कटेशाय मङ्गलम्। श्रग्घोषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। सहस्रशीर्षा सहस्राक्ष सहस्रपाद स भूमिं विश्वतो अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनाधिरोहति एतावानस्य महिमा अदाच्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपो अत्यरिच्यत पश्चाद्भूमिमथ पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वद वसन्तो अस्यासीदाज्यम् ग्रीष्मजिध्मशरद्धविः सप्तास्यासन्वरिधयः त्रिसप्तसमिधः कृताः देवायद्यज्ञं तन्वानाः अबध्रन् पुरुषं वशं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्याऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संहृतं वृषदाज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्त्वजे तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागुंसजज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादस्व अजायन्त ये के च भजाततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधः कतिधां व्यकल्पयन् मुखं किमस्य कौ बाहो कावोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ओरोददस्य यद्वैस्यः। पद्भ्यागोशोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽद्योस्तमवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागो अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनो यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च दस्रः विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्तजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यस्तम्भूतः पृथिव्यैरसाच्च रात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। हरिः ஓம். குணங்கம் விளையாட பொழுது எங்கொண்டு புலி பழங்கொண்டு இங்கத்தன போதும் இருந்த குணங்கம் விளையாட பொழுது எங்கொண்டு புலி பழங்கொண்டு இங்கத்தன போதும் இருந்தேன் கண்ணுகளோட செவையல் கட்டரம்பு பிடித்து நவராமரம் சாய்த்தாய் நீ பிறந்த திருவோச்சிமலையுள்ள கண்டு பிணையம் நில்லாத நீரோடு நெல்லி கடாரத்தில் போரித்து வைத்த உணர்ப்பினில் வந்த கடிய சகடம் உதைத்து மஞ்சளம் செங்கல் நீரின் வாசிகையும் நாறு சார்ந்த சிற்றுண்டி அக்காரம்பாலில் கலந்து பிளமென் முளையார்கள் சிறுபுறம் பேசிச் சிரிப்ப குடத்தையுருட்டி இளம்பிள்ளை கிள்ளி எழுப்பி கனிகள் தருவன் ஒளிகடலோத நீர் போல பாழுந்தயிரும் கடைந்துரிமேல் வைத்தவன் தாயலர் தோற்றம் என்பதனால் பிறர் கட்டி கனிகள் உதிரையறிந்து நல்ல நம்பி நீ பிறந்த திருநன்னாளவினில் புக்கு பொழுது அலைந்த பொன்மேனே தனயமிலாதாய் நப்பின்னை காணில் பார்மலை மேலிரத்து கண்ணபிரானையுக பார்மலிதல் புதுவைக்கோன் பட்டர் பிரான் சொன்ன பார்மலை மேலிரத்து கண்ணபிரானையுக பார்மலிதல் புதுவைக்கோன் பட்டர் பிரான் சொன்ன பாட விராவணந்தன் முதுமதில் இளங்கமே என்பலாம் முருகையொக்கிட்டு என்னுடைய நெஞ்சம் விராவணந்தன் முதுமதில் இளங்கமே என்பலாம் முருகையொக்கிட்டு என்னுடைய நெஞ்சம் என்னாலோடு போய் கண்ணுகள் மேய்த்த மறியோடு மயிர்ச்சாயல் பின்னை மணாலா நீராட்டமாடுகளோடு போய் கண்ணுகள் மேய்த்த மறியோடு மயிர்ச்சாயல் பின்னை மணாலா நீராட்டமைத்து வைத்தங்குடையாய் திருநாள் திருவோணமென்னேடு நாளும் செய்யா கரியம் கலத்த தரிசியமாக்கி வைத்தங்குடையாய் திருநாள் திருவோணமென்னேடு நாளும் செய்யா கரியம் கலத்த தரிசியமாக்கி வைத்தேன் கண்ணாணி நாளை தொட்டு கண்ணின் பின்போகேல் கோலம் செய்திங்க இரு. भगवतोऽस्य दैवे प्रपद्ये माता योदयस्तया पट्टनाद श्रीभक्तिदार कुलशेखर योगिवाह भक्ताग्रेण श्रीमत्पराङ्कुशगणं प्रणतोऽस्मि नित्यं भवत्वा परवासुदेवं रङ्गेयं राजपहर्यणीयं प्रापोदकेभ्यो कुलसूक्तिमालां भक्ताङ्ग्रेण भगवन्तमेडे மண்டதிரத்தவையால் தண்டமானை பலியுணர்த்தும் கதிரவன் குணதேசகரம் வந்தனைந்தான் கடையருலகண்ணது காலை அம்பொழுதாய் மதுபெருந்தொழுகின மாமலரெல்லாம் வானவரசர்கள் வந்து வந்து அதிர்களில் அலகடல் போன்றுள்ளது எங்கும் அரங்கத்தம்மா பள்ளி எழுந்தருளாச்சிகரம் வந்தனைந்தான் கடையருலகண்ணது காலை அம்பொழுதாய் மதுபெருந்தொழுகின மாமலரெல்லாம் வானவரசர்கள் வந்து வந்து கொழுமலரணவை கூர்ந்தது குணேச மார்த்தமிது போ எழுந்தின மலரனை பள்ளி கொள்ளண்ணம் ஏன் பணி நனைந்ததமிரம் பசத்தனன் மணிமதி இவனோ பாயுருலகன்னது மணலிடைக்கீறி வன்பாளர் வைகரை கோர்ந்தது மாறுதமிதுவோ அடலொளி திகழ்தரு தீரியந்தடக்கை அரங்கத்தம்மா மாயர்கள் வேங்குழலோதயம் இடமனை குரலம் ஈட்டிய விசது பரந்தன பயனுள் இறந்தன சுரம்பின விளங்கையர் பாட்டிய வர்ஜலை வானவரேரே மாமுனி வேலையை காத்து களின் வாய் போயத்து கங்கொள் புகுந்தது புலரே கலந்தது குணதிசை கனைகள் அரவம் களிவண்டம் இழத்திய கலந்தரடமவரோ இறையவர் 11 விடையருமவரோ மருவியமிலன நர்முகணிவனோ மருதரும் மதுக்களம் வந்து ஆடலும் பாடலும் கூட்டங்கள் இவையோ அருந்தவ முனிவரும் மருதருமவரோ இந்திரநாணயந்தானம் வந்திவனோ எம்பெருமானுண கோயிலின் வானவர் வாயுர வழங்க மானதிக விளையுன் கண்ணாடி முதலா எம்பெருமான் படிமை களங்காண்டற்கு ஏற்பன வாயின கொண்டு நாரதர் புகுந்தனர் இவரோ தோன்றிட இரவியல் துளங்கொலி பரப்பி அம்பரதலத்தளே யாழ் முழவமோடு ஜதிகளுமே கீதங்கள் பாடினர் கிண்ணரர் கருடர்கள் கந்தர்வர் மாதவர் வானவர் சாரணர் இயக்கர் சிக்கர் மயங்கினர் திருவடி தொழுவான் மலர்ந்தன இவையோ கதிரவன் கனகடல் முளைத்தனிவனோ துடியடையார் சிறுகுடல் பிளந்து தரி துகளோடு தருணர் சோழங்கள் மலர்ந்தன இவையோ கதிரவன் கனகடல் முளைத்தனிவனோ துடியடையார் சிறுகுடல் பிளந்து தரி துகளோடு தருணர் சோழ அன்னவயல் புதுவையாண்டாள் அரங்கற்கோ பண்டதிருப்பாவை பல்பதியம் இசையால் பாடி கொடுத்தாள் நற்பாமாலை பூமாலை சூடி கொடுத்தாள் சொல்லு தொல்பாவை பாடியவல்ல பல்வனையாய் நாடினி நாங்கடவா வண்ணமேலகு அவர்களை திங்கள் மன்னரந்தனாளால் நிராடப்போது பேர் பதுப்பினோனருளையேர் சேர்மல்குமாய்ப்பாடு செல்வச் சிறுமீர்கால் கூர்வேல் கொடுந்துருளநந்த கோபன் கண்ணிய சோலை இளஞ்சிங்கம் கால்மேனி சங்கன் கருமயம் போல் முகத்தான் நாராயணே நமக்கே பரதருவான் திங்கள் மதனிறைந்தனாளால் நிராட பாடப் பொதுவேர் பொதுவினோடருளையேர் சீர்மிகுமாய்ப்பாடி செல்வச் சிறுமீர்கால் கூர்வேல் கொடுந்துருளன் நந்த கோபன் சிங்கம் கார்மேனி சங்கன் கருமதியம்போல் முகத்தான் நாராயணனே நமக்கே வருவான் வாழ்வீர்கள் நாமும் நம்பாவைக்கு செய்யும் கிருசைகள் களீரோ பார்க்கடலுள் பையத்து என்ன பரமனடிபாடி நெய்யுண்ணோம் பாழுண்ணோம் நாட்காலே நெய்யிட்டெழுதோம் மலரிட்டு நாமுடியோம் செய்யான் செய்யோம் தீக்குறளை சொன்னோம் ஐயமும் பிச்சையமாந்தனும் கைகாட்டி உயுமாறு வந்தேலோரும் பாவாய். அளந்த உத்தமன் பெயர் பாடி நாங்கள் நம்பாவைக்கு சாத்து நீராடினால் திங்கள் நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெரும் சென்னல் ஊடுகையில் உங்களை போதில் புரிவண்டு கண்படுப்பா தேங்காதே புக்கிருந்தது தமிழவத்தி வாங்க குடமிறக்கம் வல்லல் பெரும்பதுக்கள் நீங்கா செல்வம் நிறைந்தேலோரும் பாவாய். அளந்த உத்தமன் பெயர் பாடி நாங்கள் நம்பாவைக்கு சாத்து நீராடினால் திங்கள் நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெரும் சென்னல் ஊடுகையில் உங்களை போதில் புரிவண்டு கண்படுப்பா தேங்காதே புக்கிருந்தது தமிழவத்தி வாங்க குடமிறக்கம் வல்லல் பெரும்பதுக்கள் நீங்கா செல்வம் நிறைந்தேலோரும் பாவாய். அண்ணா ஒண்ணு நீகைகிற வேளாடியுள் புக்கு முகர்ந்து கொடார் தேறி ஒளி முதல்வன் உருவம் போல் மிகரத்து பாடியந்தோளுடை பத்மநாபன் அடிபோல் மின்னி வலம்புரி போல் நின்னதிருந்து தாழாதே சார்ந்த உதைத்த சகலை போல் வானவுலகில் பெய்தாய் நாங்களும் மார்கள் நீராட மகிழ்ந்தேலோரும் மதுரமைந்தனை துயபெருநீர் முனைத்திருவனை ஆயர் குலத்தினில் தோன்றும் மணி விளக்கை தாயை குடல் விளக்கம் செய்த தாமோதரனை தூயோமாய் வந்தனாம் தோழர் தோவித்தொழு வாயினால் பாடி மனத்தினால் சிந்திக்கா போயபிடம் போதர்வான் நிறவும் தீநீர் தோஷாவும் செப்பேலோரும் பாவாய். புள்ளரையன் கோயில் வளவளி சங்கன் பேரரவங்காட்டிலையோ பிள்ளாய் எழுந்திராய் வேவிலொளஞ்சுண்டு கள்ளச்சகடங்களக்களியக்கால வெள்ளத்தவையில் தொழிலமரம் தவித்தினை உள்ளத்தைக் கொண்டு முனிவர்களும் யோகிகளும் மெல்ல விழுந்தது என்ன பேரகம் உள்ளம் புகுந்து கொழுந்தேலோரும் பாவாய். மானச்சாத்தங்களந்து பேதின பேச்சரவங்கேட்டிலையோ பெய்ப்பண்ணே காசும் பிறப்பும் கலகலப்பக்கை பேர்த்து வாதனருங்குடலாச்சிய கேட்டிலையோ நாயக பெண்பிள்ளா நாராயணன் மூர்த்தி கேழ்வரை பாடும் கேட்டே கிடத்தியோ தேசமுடையாய் துறையலோரும் பாவாய். வெள்ளன் திருவீடு மெய்வான் பிறந்தனகான் மெக்குள்ள பிள்ளைகளம் போவான் போகின்னாரை போ பாவாய் எழுந்திராய் பாடிப்படை கொண்டு பாவாய் பிளந்தானை மல்லை மாட்டியா தேவாதி தேவனை சொன்னாம் ஜெயித்தாள் ஆவாய் நாராயணருளேலோரும் பாவாய். விளக்கரியாது பங்கமளத்துயிலனமேல் கண்மலரும் மாமான் மகளே மணிக்கதபம் தாழ் திரவாய் மாமீரவளை எழுப்பி உன்மகள்தான் உமையோ அன்னிச்சவிடானந்தலோ யமப்பெருந்தியல் மந்திரப்பட்டாளோ மாமாயன் மாதவன் வைகுந்தன் என்னும் நாமம் பலவும் நவீனேலோரும் பாவாய். புகிண்ணம்மனாய் மாற்றமந்தாரோ வாசல் திரவாதார் நாற்றத்துழாய் முடி நாராயணன் நம்மால் போற்ற பரிதரும் புண்ணியனால் பந்தொருநாள் வாழ்ந்தத்தின் வாழ்வீழ்ந்த கும்பகர்ணனும் தோற்றுமனக்கே வருந்தேல் தான் தந்தானோ ஆத்தோனந்தருடையாய் பழகரந்தே சத்தாஹர் தோழ்மார் எல்லாரும் வந்தோம் முத்தம் போந்து முகில் வண்ணன் பேர்பாரா சித்தாதே பேசாதே செல்வ பெண்டாட்டி நீ எத்தக்கரங்கு பொருளேலோரும் பாவாய். கண்ணுக்கிறங்கே நினைத்த முளபலியேரண்டு பால் சோரா நினைத்தெல்லாம் சேராக்கம் நச்சல் வந்தங்காய் பனைத்தல வீடனின் வாதல் கடப்பத்திலே தென்னிலங்கை கோமானை செத்தா மனத்து கிணியானை பாடலும் நீ வாழ்கிறவாய் இனித்தான் எழுந்திராய் இதென்ன வேதக்கம் மனத்திலத்தார வருந்தேலோரும் பாவாய். கீண்டானை பொல்லாவரக்கனை கிள்ளி கிளந்தான கேட்டும் வாடிப்போ பிள்ளைகள் எல்லாரும் பாவை கிளம்புக்கார் வெள்ளி இழந்த வியாழன் உறங்கி உள்ளம் சிலம்பினான் போதனை கண்ணினாய் குள்ள குளிர குடந்து நீராடாதே பள்ளி கிணத்தியோ பாவாய் நன்னாளால் கள்ளம் தவிர்த்து கலந்தேலோரும் பாவாய். தோட்டத்து வாவையுள் செங்கல் நீர் வாழ் நிகழ்ந்தாம்பல் வாய் கூம்பினகான் செங்கல் பொடி கூற வெண்பல் தவர்த்தவர் தங்கள் திருக்கோயில் செங்கடுவான் எங்களை முன்னம் எழுப்புவான் வாய் பேசும் நங்காய் எழுந்திராய் நானாதாய் நாவுடையாய் எங்களதக்க நங்கமேற்போதரகன் நேர்வள்ளை உன் கட்டுரைகள் பண்டை உன் வாயிருதம் வள்ளீர்கள் நீங்களே நானேதானாய் எல்லாரும் போந்தார் போந்தார் போந்தன்னை நந்தகோபுரனுடைய கோயில் காப்பானே குடித்தோணம் தோரண வாதல் காப்பானே மணிக்கதவம் தாழ் திரவாய் ஆயர் சிறுமிரோம் தூயோமாய் வந்தோம் துயப்பாடுவான் வாயால் முன்ன வண்ணம் மாத்தாதே நந்தகோபுரனுடைய கோயில் காப்பானே குடித்தோணம் தோரண வாதல் காப்பானே மணிக்கதவம் தாழ் திரவாய் ஆயர் சிறுமிரோம் தூயோமாய் வந்தோம் துயப்பாடுவான் வாயால் முன்ன வண்ணம் மாத்தாதே அம்மா செய்யம் எம்பெருமானந்த கோபாலா இளந்திராய் கும்பனார்க்கெல்லாம் கொழுந்தே குலவிளக்கே எம்பெருமாட்டிய சோதாயந்தோள்வழி அண்ணன் கோபாலன் மருமகளென பின்னாய் கந்தங்கமலங்குடலே கருதரவாய் வந்தங்கோழிகளை தோல்வழி அண்ணந்த கோபாலன் மருமகளேன பெண்ணாய் கந்தங்கமலங்குடலே கருதரவாய் வந்து எங்கம் கோழி இழைத்தனர் பந்தல் மேல் பலகால் கோயில் நங்கள் கோவிடகான் பந்தார் மேய்த்தனன் பேர்பாடா செந்தாமரை கையால் சீரார் வளையலிப்பா வந்திரவாய் கோட்டுக்கால் கட்டில் மேல் மத்தன்ன பஞ்சதயனத்தின் மேலேறி கொத்தளர் பூங்குழல் நப்பின்ன கொங்க மேல் வச்ச கிடந்த மலர் மார்பாவாய் திரவாய் நீ உண்மனால் என எத்தனை போதும் திருட ஒட்டாய் கான் எத்தனை ஏலம் பிரிவாத்தகில்லாயால் தத்தவண்ண தகவேலோரும் பாவாய் 33 மலர்க்கு முன் செல்லே கப்பந்த வெற்கங்களியது விரலாய் சப்பமுடையாய் திலருடையாய் சத்தார்க்கு வெப்பங்கொடுக்கும் மாத்தாலே பால்துரியம் வள்ளல் வரும்பதுக்கள் ஆற்றப் படைத்தான் மகனே அறிவுராய் ஊற்றமுடையாய் பெரிய காலத்தரசர் அபிமான பங்கமாய் வந்திரன் பள்ளி கட்டில் கீழே சங்கமருப்பார் போல் வந்து பெய்தோம் கிங்கிணிவாய் செய்த தாமரை மண்ணை கடந்துறங்கம் சிறியதங்கம் அறிவொத்தத்தை வளைத்து வேறு மயர் பொங்க எப்பாடம் பேர்ந்ததரே மூரு நிமிர்ந்து முழங்கி மண்ணை கடந்துறங்கம் சிறிய சிங்கம் அறிவொற்றத்தை வளைத்து வேறு மயர் பொங்க எப்பாடம் பேர்ந்ததரே மூரு நிமிர்ந்து முழங்கி அடி போத்தி சன்னங்கத்தன்னிலங்க சத்தாய் திரள் போத்தி பொன்னாச்ச கடமுதைத்தாய் புகழ் போத்தி கண்ணு குணிலாய் எறிந்தாய் கடல் எடுத்தாய் குணம்போத்தி வளர்ந்தாய் அடி போத்தி சன்னங்கத்தன்னிலங்க சத்தாய் திரள் போத்தி பொன்னாச்ச கடமுதைத்தாய் புகழ் போத்தி கண்ணு குணிலாய் எறிந்தாய் கடல் எடுத்தாய் குணம்போத்தி வெண்ணபகை கலக்கும் நின் கையில் வேல் போத்தி என்னும் ஜெயமே எத்திப்படை கொள்வான் நீயாம் வந்தோம் இறங்கேலோரும் பாவாய். மகனாய் பிறந்து ஓரிரவில் ஒருத்தி மகனாய் ஒளித்து வளர தரிக்கிலானாகித்தான் தீங்கு நினைந்த கருத்தை பிழைப்பித்து வந்தோம் பரதவியாயில் திருத்தக்க செல்வம் ஜெயம் யாம் பாடி வருத்த வந்தேருந்து மகிழ்ந்தேலோரும் பாவாய். மணிவண்ணா மார்கழி நீராடுவான் மலையார் செய்வனகள் வேண்டுவன கேட்டியல் நலத்தையெல்லாம் நெடுங்க முரள்வன பாலண்ண வண்ண துன்பாஞ்சல் சங்கங்கள் போய் பாடுவே சால பெரும்பறையே பல்லாண்டு ஜெயிப்பார் வள்ளம் சீர் கோவிந்தா உந்தன்னை பாடிப்பறை கொண்ட யாம்பரு சம்மானம் நாடு புகழும் பரிசினால் நன்னாக சுடகமே தோள் வளைய தோட செவிப்பு. பெண்ணே. பால் சோர் முழங்கை வழிவார கூடியிருந்து குளிர்ந்தேலோரும் பாவாய். வெள்ளம் சேர் கோவிந்தா உந்தன்னை பாடிப்பறை கொண்டு யாம் பரிசம்மானம் நாடு புகழும் பரிசினால் நன்னாக சுடகமே தோள் வளையே தோடே செவி பாடகமே என்னனைய பல்லடம் யாமணி ஓம் ஆட இருப்போம் அதன் பின்னே பால் சோறு முடை வழிவார கூடியிருந்து குளிர்ந்தேலோரும் பாவாய். சன்ன காணம் சேர்ந்துண்டோம் அறிவொன்றுமில்லாதாய் குலத்து உந்தன்னை பிறவி பரிந்தனை புண்ணியம் யாமுடையோம் குறையொன்றுமில்லாத கோவிந்தா. அறியாத பின்னாளோம் அன்பினால் உந்தன்னை சிறுபேரழைத்தனும் சீரியலாதே இரவாணி தாராய் பறையலோரம்பாவாய். அவகள் பெண் சென்ன காணம் சேர்ந்துண்போம் அறிவொன்றுமில்லாத ஐக்குளத்து உந்தன்னை பிறவி பெருந்தனை புண்ணியம் யாமுடையோம் குறையொன்றுமில்லாத கோவிந்தா. அறியாத பிள்ளாம் அன்பினால் உந்தன்னை சிறுபேரழைத்தனவும் சீரியலாதே இரவாணி தாராய் பறை ஏலோரம் பாவாய். பரஸ்மை பிரம்மணே பூர்ணகாமாய பரமாத்மனே பிரீஜே பரதத்வாய வெங்கடேசாய மங்களம். सर्वैस्य पूर्वैराचार्यैः ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः, ओम वासुदेवाय नमः, ओम संकर्षणाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षजाय नमः, ओम नारसिंहाय नमः, ओम अच्युताय नमः, ओम जनार्दनाय नमः, ओम उपेन्द्राय नमः, ओम हरये नमः, ओम श्रीकृष्णाय नमः, ओम श्री वेंकटेशाय नमः, ओम विरूपाक्षाय नमः, ओम विश्वेशाय नमः, ओम विश्वभावनाय नमः, ओम विश्वसृजे नमः, ओम विश्वसम्मत्रे नमः, ओम विश्वप्राणाय नमः, ओम विराट्वपुषे नमः, ओम शेषाद्रिनिलयाय नमः, ओम अशेषभक्तदुःखप्रणाशनाय नमः, ओम शेषस्तुत्याय नमः, ओम शेषसागिने नमः, ओम विशेषज्ञाय नमः, ओम विभवे नमः, ओम स्वभुवे नमः, ओम विष्णवे नमः, ओम जिष्णवे नमः, ओम वर्धिष्णवे नमः, ओम उत्सगिष्णवे नमः, ओम सगिष्णुकाय नमः, ओम भ्राजिष्णवे नमः, ओम ग्रजिष्णवे नमः, ओम वर्तिष्णवे नमः, ओम भरिष्णुकाय नमः, ओम कालयन्त्रे नमः, ओम कालगोत्रे नमः, ओम कालाय नमः, ओम कालान्तकाय नमः, ओम अखिलाय नमः, ओम कालगम्याय नमः, ओम कालकण्ठवन्ध्याय नमः, ओम कालकलेश्वराय नमः, ओम शम्भवे नमः ॐ स्वयंभुवे नमः ॐ अम्भोजनाभये नमः ॐ स्तम्भिदवारिधये नमः ॐ अम्भोधिनन्दिने जानये नमः ॐ शोणाम्भोजपदप्रभाय नमः ॐ कम्बुग्रीवाय नमः ॐ सम्बरारिरूपाय नमः ॐ सम्बरजक्षणाय नमः ॐ बिम्बाधराय नमः ॐ बिम्बरूपिणे नमः ॐ प्रतिबिम्बक्रियादिगाय नमः ॐ गुणवते नमः ॐ गुणगम्याय नमः ॐ गुणातीताय नमः ॐ गुणप्रियाय नमः ॐ दुर्गुणध्वंसकृते नमः ॐ सर्वसुगुणाय नमः ॐ गुणभासकाय नमः ॐ परेशाय नमः ॐ परमात्मने नमः ॐ परस्मै ज्योतिषे नमः ॐ पराये गतये नमः ॐ परस्मै पदाय नमः ॐ वियद्वाससे नमः ॐ पारम्पर्यशुभप्रदाय नमः ॐ ब्रह्माण्डगर्भाय नमः ॐ ब्रह्मण्याय नमः ॐ ब्रह्मसृजे नमः ॐ ब्रह्मबोधिताय नमः ॐ ब्रह्मस्तुत्याय नमः ॐ ब्रह्मवादिने नमः ॐ ब्रह्मचर्यपरायणाय नमः ॐ सत्यव्रतार्थसन्तुष्टाय नमः ॐ सत्यरूपिणे नमः ॐ झषाङ्गवते नमः ॐ सोमकप्राणहारिणे नमः ॐ आणीदाम्नायाय नमः ॐ अब्धिसञ्जराय नमः ॐ देवासुरवरस्तुत्याय नमः ॐ पदन्मन्दरधारक नमः ॐ धन्वन्तरके नमः ॐ कच्छपाङ्गाय नमः ॐ पयोनिधिविमन्तकाय नमः ॐ अमरामृतसन्धात्रे नमः ॐ धृतसम्मोहिने वपुषे नमः ॐ हरमोहकमायाविने नमः ॐ रक्षसन्दोगभञ्जनाय नमः ॐ हिरण्याक्षविदारिणे नमः ॐ यज्ञाय नमः ॐ यज्ञविभावनाय नमः ॐ यज्ञयोर्वेसमुद्धत्रे नमः ॐ लीलाक्रोडाय नमः ॐ प्रतापवते नमः ॐ दण्डकासुरविध्वंसिने नमः ॐ वक्रदंष्ट्राय नमः ॐ क्षमाधराय नमः ॐ गन्धर्वशापकरणाय नमः ॐ पुण्यगन्धाय नमः ॐ विचक्षणाय नमः ॐ कराळवक्त्राय नमः ॐ सोमार्कनेत्राय नमः ॐ षड्गुणवैभवाय नमः ॐ श्वेतघोणिने नमः ॐ घूर्णिदभ्रुवे नमः ॐ घुर्घुरध्वनिविभ्रमाय नमः ॐ द्राघीयसे नमः ॐ नीलकेशिने नमः ॐ जाग्रदम्बुजलोचनाय नमः ॐ घृणावते नमः ॐ घृणिसम्मोहाय नमः ॐ महाकालाग्नितिधितये नमः ॐ ज्वालाकराळवदनाय नमः ॐ महोल्काकुलवीक्षणाय नमः ॐ शटानिर्भिन्नमेघौघाय नमः ॐ दंष्ट्रारुक्व्याप्तदिक्तटाय नमः ॐ उच्छ्वासाकृष्टभूतेशाय नमः ॐ निःश्वासत्यक्तविश्वसृजे नमः ॐ अन्तर्ब्रह्मजगद्गर्भाय नमः ॐ अनन्ताय नमः ॐ ब्रह्मकपालकृते नमः ॐ उग्राय नमः ॐ वीराय नमः ॐ महाविष्णवे नमः ॐ ज्वलनाय नमः ॐ सर्वतोमुखाय नमः ॐ नृसिंहाय नमः ॐ भीषणाय नमः ॐ भद्राय नमः ॐ मृत्युमृत्यवे नमः ॐ सनातनाय नमः ॐ सभास्तम्भोद्भवाय नमः ॐ भीमाय नमः ॐ शिरोमालिने नमः ॐ महेश्वराय नमः ॐ द्वादशादित्यचूडालाय नमः ॐ कल्पधूमशटाच्छवये नमः ॐ हिरण्यघोरस्थलभिन्नकाय नमः ॐ सिंहमुखाय नमः ॐ अनघाय नमः ॐ प्रह्लादवरदाय नमः ॐ धीमते नमः ॐ भक्तसङ्घप्रतिष्ठिताय नमः ॐ ब्रह्मरुद्रादिसंसेव्याय नमः ॐ सिद्धसाध्यप्रपूजिताय नमः ॐ लक्ष्मीनृसिंहाय नमः ॐ देवेशाय नमः ॐ ज्वालाजिह्वान्त्रमालिकाय नमः ॐ खड्गिने नमः ॐ खेटिने नमः ॐ महेश्वासिने नमः ॐ कपालिने नमः ॐ मुशलिने नमः ॐ हलिने नमः ॐ पाशिने नमः ॐ शूलिने नमः ॐ महाभागवे नमः ॐ ज्वरघ्नाय नमः ॐ रोगलुण्ठकाय नमः ॐ मौञ्जूजे नमः ॐ चात्रकाय नमः ॐ दण्डिने नमः ॐ कृष्णाजिनधराय नमः ॐ वटवे नमः ॐ अधीतवेदाय नमः ॐ वेदान्तोद्धारकाय नमः ॐ ब्रह्मणैष्टिकाय नमः ॐ हेणशयनप्रीताय नमः ॐ आदितेयाय नमः ॐ अनघाय नमः ॐ हरके नमः ॐ संवित्प्रियाय नमः ॐ सामवेद्याय नमः ॐ बलिवेश्म। प्रतिष्ठिताय नमः। ओम बलिक्षालितपादाब्जाय नमः। ओम विद्यावलिविमानिताय नमः। ओम त्रिपादभूमिस्वीकर्त्रे नमः। ओम विश्वरूपप्रदर्शकाय नमः। ओम धृतत्रिविक्रमाय नमः। ओम स्वाङ्घ्रीनखभिन्नाण्डकर्पराय नमः। ओम पश्चादवाग्निधारापवित्रजगत्रियाय नमः। ओम विधिसम्मानिताय नमः। ओम पुण्याय नमः। ओम दैत्ययोर्द्रे नमः। ओम जयोर्जिताय नमः। ओम सुरराज्यप्रदाय नमः। ओम शुक्रमदहृदय नमः। ओम सुगदीश्वराय नमः। ओम जामदग्न्याय नमः। ओम कुठारिणे नमः। ओम कार्तवीर्यविदारणाय नमः। ओम रेणुकायाशिरोकारिणे नमः। ओम दुष्टक्षत्रियमर्तनाय नमः। ओम वर्चस्विने नमः। ओम दानशीलाय नमः। ओम धनुष्मते नमः। ओम ब्रह्मवित्तमाय नमः। ओम अत्युदग्राय नमः। ओम समग्राय नमः। ओम निक्रोधाय नमः। ओम दुष्टनिग्रहाय नमः। ओम रविवंशसमुद्भूताय नमः। ओम राघवाय नमः। ओम भरताग्रजाय नमः। ओम कौसल्यातनयाय नमः। ओम रामाय नमः। ओम विश्वामित्रप्रियङ्कराय नमः। ओम ताटकारगे नमः। ओम सुभागुग्नाय नमः। ओम बलादिबलमन्त्रवते नमः। ओम अहल्याशापविच्छेदिने नमः। ओम प्रविष्टजनकालयाय नमः। ओम स्वयंवरसभासंस्थाय नमः। ओम ईशशापप्रभञ्जनाय नमः। ओम जानकीपरिणेत्रे नमः। ओम जनकादीश संस्तुताय नमः। ओम जमदग्निधनुजादयोर्द्रे नमः। ओम अयोध्याधिपाग्रण्ये नमः। ओम पितृवाक्यप्रतीपालाय नमः। ओम त्यक्तराज्याय नमः। ओम सलक्ष्मणाय नमः। ओम ससीताय नमः। ओम चित्रकूटस्थाय नमः। ओम भरदाकितराज्यकाय नमः। ओम काकदर्पप्रकर्त्रे नमः। ओम दण्डकारण्यवासकाय नमः। ओम पञ्चवटीविहारिणे नमः। ओम स्वधर्मपरिपोषकाय नमः। ओम विराधग्ने नमः। ओम अगस्त्यमुख्यमुनिसम्मानिताय नमः। ओम पुंसे नमः। ओम इन्द्रशापधराय नमः। ओम खड्गधराय नमः। ओम अक्षयसायकाय नमः। ओम करान्तकाय नमः। ओम दूषणारगे नमः। ओम त्रिशिरस्कर्पवे नमः। ओम वृषाय नमः। ओम शूर्पणखानासाच्चेत्रे नमः। ओम वल्कलधारकाय नमः। ओम जटावते नमः। ओम पर्णशालास्ताय नमः। ओम मारीचबलमर्तकाय नमः। ओम पक्षिराट्कृतसंवादाय नमः। ओम रवितेजसे नमः। ओम महाबलाय नमः। ओम सबर्यानीतफलभुजे नमः। ओम हनुमत्परितोषिताय नमः। ओम सुग्रीवाभयदाय नमः। ओम दैत्यगाय क्षेपणभासुराय नमः। ओम सप्तसाळसमुक्षेत्रे नमः। ओम वालिहृदय नमः। ओम कपिसंभृताय नमः। ओम वायुसूणकृता सेवाय नमः। ओम त्यक्तपम्पाय नमः। ओम कुशासनाय नमः। ओम उदन्वत्तिरगाय नमः। ओम सूराय नमः। ओम विभीषणवरप्रदाय नमः। ओम सेतुकृते नमः। ओम दैत्यग्ने नमः। ओम प्राप्तलङ्काय नमः। ओम अलङ्कारवते नमः। ओम अधिकाय शिरक्षेत्रे नमः। ओम कुम्भकर्णविभेदनाय नमः। ओम दशखण्डशिरोध्वंसिने नमः। ओम जाम्बवत्प्रमुखाप्रदाय नमः। ओम जानकीशाय नमः। ओम सुराध्यक्षाय नमः। ओम साकेतेशाय नमः। ओम पुरातनाय नमः। ओम पुण्यश्लोकाय नमः। ओम वेदवेद्याय नमः। ओम स्वामितीर्थनिवासकाय नमः। ओम लक्ष्मीधरकेलिलोलाय नमः। ओम लक्ष्मीशाय नमः। ओम लोकरक्षकाय नमः। ओम देवकीगर्भसम्भूताय नमः। ओम यशोदेक्षण लालिताय नमः। ओम वसुदेवकृतस्तोत्राय नमः। ओम नन्दगोपमनोगराय नमः। ओम चतुर्भुजाय नमः। ओम कोमलाङ्गाय नमः। ओम गतावते नमः। ओम नीलकुन्तलाय नमः। ओम पूतनाप्राणसंहर्त्रे नमः। ओम तृणावर्तवनासनाय नमः। ओम गर्गारोपितनामाङ्काय नमः। ओम वासुदेवाय नमः। ओम अधोक्षजाय नमः। ओम गोपिकास्तन्यपायिने नमः। ओम बलभद्रानुजाय नमः। ओम अच्युताय नमः। ओम वैयाघ्रणकभूषाय नमः। ओम वत्सजिते नमः। ओम वत्सवर्धनाय नमः। ओम क्षीरसारासनरताय नमः। ओम दधिभाण्डप्रमर्तनाय नमः। ओम नवनीतापहर्त्रे नमः। ओम नीलनीरदभासुराय नमः। ओम आभीरदृष्टदौर्जन्याय नमः। ओम नीलपद्मनिभाणनाय नमः। ओम मातृदर्शितविश्वास्याय नमः। ओम मुलूखलनिबन्धनाय नमः। ओम नलकूपरसापान्ताय नमः। ओम गोधूलीचुरिदाङ्गकाय नमः। ओम गोसङ्घरक्षकाय नमः। ओम श्रीसाय नमः। ओम बृन्दारण्यनिवासकाय नमः। ओम वत्सान्तकाय नमः। ओम बखद्वेषिणे नमः। ओम दैत्याम्बुदमगानिलाय नमः। ओम महाचकरचण्डाग्रगे नमः। ओम सकटप्राणखण्डकाय नमः। ओम इन्द्रसेव्याय नमः। ओम पुण्यगात्राय नमः। ओम खरजिते नमः। ओम चण्डदीधितपक्वपलाशिने नमः। ओम कालीयपणिदर्पघ्ने नमः। ओम नागपत्नी स्तुतिप्रीताय नमः। ओम प्रलम्बासुरखण्डनाय नमः। ओम दावाग्निबलहारिणे नमः। ओम फलहारिणे नमः। ओम गदाग्रजाय नमः। ओम गोपाङ्गनाचलचोराय नमः। ओम पाथोलीलाविशारदाय नमः। ओम वंशगानप्रवीणाय नमः। ओम गोपीहस्ताम्बुजार्चिताय नमः। ओम मुनिपत्न्याहृदाहाराय नमः। ओम मुनिश्रेष्ठाय नमः। ओम मुनिप्रियाय नमः। ओम गोवर्धनाद्रिसन्धत्रे नमः। ओम सङ्क्रन्दनतमोपकाय नमः। ओम चतुर्थ्यानविलासिने नमः। ओम रासक्रीडापरायणाय नमः। ओम वरुणाभ्यर्चिताय नमः। ओम गोपीप्रार्थिताय नमः। ओम पुरुषोत्तमाय नमः। ओम अक्रूरस्तुतिसम्प्रीताय नमः। ओम कुब्जाय वनदायकाय नमः। ओम मुष्टिकोरप्रकारिणे नमः। ओम चाणूरोदरधारणाय नमः। ओम मल्लयुद्धाग्रगण्याय नमः। ओम पितृबन्धनमोचकाय नमः। ओम अत्तमातङ्गपञ्चास्याय नमः। ओम कंसग्रीवाणिकर्दनाय नमः। ओम उग्रसेनप्रतिष्ठात्रे नमः। ओम रत्नसिंहासनस्थिताय नमः। ओम कालनेमिखलद्वेषिणे नमः। ओम मुचुकुन्दवरप्रदाय नमः। ओम साल्वसेवितदुर्धर्षराजस्मयनिवारणाय नमः। ओम रुक्मीगर्वापहारिणे नमः। ओम रुक्मिणीनयनोत्सवाय नमः। ओम प्रद्युम्नजनकाय नमः। ओम कामिने नमः। ओम प्रद्युम्नाय नमः। ओम द्वारकाधिपाय नमः। ओम मल्याकर्त्रे नमः। ओम महामायाय नमः। ओम जाम्बवत्कृतशङ्कराय नमः। ओम जाम्बूणदाम्बरधराय नमः। ओम गम्याय नमः। ओम जाम्बवती विभवे नमः। ओम कालिन्दी प्रतिधारामकेळये नमः। ओम गुञ्जावतंसकाय नमः। ओम मन्दारसुमणो भास्वते नमः। ओम सजीषाभीष्टदायकाय नमः। ओम छत्राजन्मानसोल्लासिने नमः। ओम सत्याजानये नमः। ओम सुभावगाय नमः। ओम सतधर्मकराय नमः। ओम सिद्धाय नमः। ओम पाण्डवप्रियकोत्सवाय नमः। ओम भद्रप्रियाय नमः। ओम सुभद्रायाभ्रार्त्रे नमः। ओम नाग्नजिति विभवे नमः। ओम किरीटकुण्डलधराय नमः। ओम कल्पपल्लवलालिताय नमः। ओम भैष्मी प्रणयभाषापते नमः। ओम मित्रविन्दाधिपाय नमः। ओम अभयाय नमः। ओम स्वमूर्तिकेलिसम्प्रीताय नमः। ओम लक्ष्मणोदारमानसाय नमः। ओम प्राग्ज्योतिषाधिपध्वंसिने नमः। ओम तत्सैन्यान्तकराय नमः। ओम अमृताय नमः। ओम भूमिस्तुताय नमः। ओम भूरिभोगाय नमः। ओम भूषणाम्बरसंयुताय नमः। ओम बहुरामाकृताक्लादाय नमः। ओम गन्धमाल्यानुलेपनाय नमः। ओम नारदादृष्टचरिताय नमः। ओम देवेशाय नमः। ओम विश्वराजे नमः। ओम गुरवे नमः। ओम बाणभागविदारकाय नमः। ओम तापज्वरविनाशकाय नमः। ओम उषोद्धर्षयित्रे नमः। ओम अव्यक्ताय नमः। ओम शिववाक्तुष्टमानसाय नमः। ओम महेशज्वरसंस्तुत्याय नमः। ओम शीतज्वरभयान्तकाय नमः। ओम निर्गराजोद्धारकाय नमः। ओम पौण्ड्रकादिवधोत्यदाय नमः। ओम विविधारिचलोद्विग्नब्राह्मणेषु दयापराय नमः। ओम जरासन्धबलद्वेषिणे नमः। ओम केशिदैत्यभयङ्कराय नमः। ओम चक्रिणे नमः। ओम चैत्यान्तकाय नमः। ओम सभ्याय नमः। ओम राजबन्धविमोचकाय नमः। ओम राजसूयकविर्भोक्त्रे नमः। ओम स्निग्धाङ्गाय नमः। ओम शुभलक्षणाय नमः। ओम धानाभक्षणसम्प्रीताय नमः। ओम कुचैलाभीष्टदायकाय नमः। ओम चत्वादिगुणगम्भीराय नमः। ओम द्रौपदीमानरक्षकाय नमः। ओम भीष्मध्येयाय नमः। ओम भक्तवश्याय नमः। ओम भीमपूज्याय नमः। ओम दयानिधये नमः। ॐ दन्तवक्त्रशिरक्षेत्रे नमः। ॐ कृष्णाय नमः। ॐ कृष्णासखाय नमः। ॐ स्वराजे नमः। ॐ वैजयन्ती प्रमोदिने नमः। ॐ बर्हिबर्गविभूषणाय नमः। ॐ पार्थकौरवसन्धानकारिणे नमः। ॐ दुःशासनान्तकारिणे नमः। ॐ बुद्धाय नमः। ॐ विशुद्धाय नमः। ॐ सर्वज्ञाय नमः। ॐ क्रतुहिंसापिनिन्तकाय नमः। ॐ त्रिपुरस्त्रीमाणभङ्गाय नमः। ॐ सर्वशास्त्रविशारदाय नमः। ॐ निर्विकाराय नमः। ॐ निर्ममाय नमः। ॐ निराभासाय नमः। ॐ निरामयाय नमः। ॐ जगन्मोगधर्मिणे नमः। ॐ दिग्वस्त्राय नमः। ॐ दिक्पदीश्वराय नमः। ॐ कल्किने नमः। ॐ म्लेच्छप्रयात्रे नमः। ॐ दुष्टनिग्रहकारकाय नमः। ॐ धर्मप्रतिष्ठाकारिणे नमः। ॐ चातुर्वर्ण्यविभागकृते नमः। ॐ युगान्तकाय नमः। ॐ युगाक्रान्ताय नमः। ॐ युगकृते नमः। ॐ युगभासकाय नमः। ॐ कामार्गे नमः। ॐ कामकारिणे नमः। ॐ निष्कामाय नमः। ॐ कामितार्थताय नमः। ॐ चवितुर्वरेण्याय भर्गशे नमः। ॐ शार्गिणे नमः। ॐ वैकुण्ठमन्दिराय नमः। ॐ हयग्रीवाय नमः। ॐ कैडभारये नमः। ॐ ग्राहघ्नाय नमः। ॐ गजरक्षकाय नमः। ॐ सर्वसंशयविच्छेत्रे नमः। ॐ सर्वभक्तसमुत्सुकाय नमः। ॐ कपर्दिने नमः। ॐ कामहारिणे नमः। ॐ कलायै नमः। ॐ काष्ठायै नमः। ॐ स्मृतये नमः। ॐ धृतये नमः। ॐ अनादये नमः। ॐ अप्रमेयोजसे नमः। ॐ प्रधानाय नमः। ॐ सनिरूपकाय नमः। ॐ निर्लेपाय नमः। ॐ निष्पृगाय नमः। ॐ असङ्गाय नमः। ॐ निर्भयाय नमः। ॐ नीतिपारकाय नमः। ॐ निष्प्रेष्याय नमः। ॐ निष्क्रियाय नमः। ॐ शान्ताय नमः। ॐ निष्प्रपञ्चाय नमः। ॐ निधये नमः। ॐ नयाय नमः। ॐ कर्मिणे नमः। ॐ अकर्मिणे नमः। ॐ विकर्मिणे नमः। ॐ कर्मेप्सवे नमः। ॐ कर्मभावनाय नमः। ॐ कर्माङ्गाय नमः। ॐ कर्मविन्यासाय नमः। ॐ महाकर्मिणे नमः। ॐ महाव्रतिने नमः। ॐ कर्मभुजे नमः। ॐ कर्मफलदाय नमः। ॐ कर्मेशाय नमः। ॐ कर्मनिग्रहाय नमः। ॐ नराय नमः। ॐ नारायणाय नमः। ॐ दान्ताय नमः। ॐ कपिलाय नमः। ॐ कामदाय नमः। ॐ शुचये नमः। ॐ दत्रे नमः। ॐ जप्त्रे नमः। ॐ अक्षमालावते नमः। ॐ गन्त्रे नमः। ॐ नेत्रे नमः। ॐ लयाय नमः। ॐ गतये नमः। ॐ शिष्टाय नमः। ॐ द्रष्ट्रे नमः। ॐ रिपुद्वेष्ट्रे नमः। ॐ रोष्ट्रे नमः। ॐ वेष्ट्रे नमः। ॐ महानटाय नमः। ॐ रोद्रे नमः। ॐ पौत्रे नमः। ॐ महायोद्रे नमः। ॐ श्रद्धावते नमः। ॐ सत्यधिये नमः। ॐ शुभाय नमः। ॐ मन्त्रिणे नमः। ॐ मन्त्राय नमः। ॐ मन्त्रगम्याय नमः। ॐ मन्त्रकृते नमः। ॐ परमन्त्रहृते नमः। ॐ मन्त्रभृते नमः। ॐ मन्त्रफलदाय नमः। ॐ मन्त्रेशाय नमः। ॐ मन्त्रविग्रहाय नमः। ॐ मन्त्राङ्गाय नमः। ॐ मन्त्रविन्यासाय नमः। ॐ महामन्त्राय नमः। ॐ महाकर्माय नमः। ॐ स्थिरधिये नमः। ॐ स्थिरविज्ञानाय नमः। ॐ स्थिरप्रज्ञानाय नमः। ॐ स्थिरासनाय नमः। ॐ स्थिरयोगाय नमः। ॐ स्थिराधाराय नमः। ॐ स्थिरमार्गाय नमः। ॐ स्थिरागमाय नमः। ॐ निःश्रेयसाय नमः। ॐ निरीगाय नमः। ॐ अग्नये नमः। ॐ निरवद्याय नमः। ॐ निरञ्जनाय नमः। ॐ निर्वैराय नमः। ॐ निरहङ्काराय नमः। ॐ निर्दम्भाय नमः। ॐ निरसूयकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तभागुरवे नमः। ॐ अनन्ताङ्घ्रये नमः। ॐ अनन्तदृशे नमः। ॐ अनन्तवक्त्राय नमः। ॐ अनन्ताङ्गाय नमः। ॐ अनन्तरूपाय नमः। ॐ अनन्तकृते नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वमूर्धिने नमः। ॐ ऊर्ध्वशाखकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वार्ध्वरक्षिणे नमः। ॐ ऊर्ध्वज्वालाय नमः। ॐ निराकुलाय नमः। ॐ बीजाय नमः। ॐ बीजप्रदाय नमः। ॐ नित्याय नमः। ॐ निदानाय नमः। ॐ निष्कृतके नमः। ॐ कृतिने नमः। ॐ महते नमः। ॐ मणीयसे नमः। ॐ गरिम्णे नमः। ॐ सुषमायै नमः। ॐ चित्रमालिकाय नमः। ओम नभस्पृशे नमः ओम नभसो ज्योतिषे नमः ओम नभस्वते नमः ओम निन्नभसे नमः ओम नभसे नमः ओम अभवे नमः ओम विभवे नमः ओम प्रभवे नमः ओम संभवे नमः ओम महीयसे नमः ओम भूर्भुवाकृतके नमः ओम महानन्दाय नमः ओम महाशूराय नमः ओम महोराशये नमः ओम महोत्सवाय नमः ओम महाक्रोधाय नमः ओम महाज्वलाय नमः ओम महाशांताय नमः ओम महागुणाय नमः ओम सत्यव्रताय नमः ओम सत्यपराय नमः ओम सत्यसंधाय नमः ओम सतांगतये नमः ओम सत्येशाय नमः ओम सत्यसंकल्पाय नमः ओम सत्यचारित्रलक्षणाय नमः ओम अंतःसराय नमः ओम अंतरात्मने नमः ओम परमात्मने नमः ओम चितात्मने नमः ओम रोचनाय नमः ओम रोचमानाय नमः ओम साक्षिणे नमः ओम शौर्ये नमः ओम जनार्दनाय नमः ओम मुकुन्दाय नमः ओम नन्दनिट्पन्दाय नमः ओम स्वर्णबिन्दवे नमः ओम पुरन्दराय नमः ओम हरिन्दमाय नमः ओम सुमन्दाय नमः ओम कुन्दमन्दारहासवते नमः ओम चन्दनारूढचण्डाङ्गाय नमः ओम आनन्दिने नमः ओम नन्दनन्दनाय नमः ओम अनसूयानन्दनाय नमः ओम अत्रिनेत्रानन्दाय नमः ओम सुनन्तवते नमः ओम शङ्खवते नमः ओम पङ्कजकराय नमः ओम कुङ्कुमाङ्काय नमः ओम जयाङ्कुशाय नमः ओम अम्भोजमकरन्दाढ्याय नमः ओम निष्पङ्गाय नमः ओम अगरुपङ्किलाय नमः ओम इन्द्राय नमः ओम चन्द्ररथाय नमः ओम चन्द्रपारगामिने नमः ओम अर्थदात्रे नमः ओम सहनाय नमः ओम सागसिने नमः ओम जैने नमः ओम तेजस्विने नमः ओम वायुविशिखिने नमः ओम तपस्विने नमः ओम तापसोत्तमाय नमः ओम ऐश्वर्योद्भूतिकृते नमः ओम भूतके नमः ओम ऐश्वर्याङ्गकलापवते नमः ओम अम्भोधिशायिने नमः ओम भगवते नमः ओम सर्वज्ञाय नमः ओम सामपारगाय नमः ओम महायोगिने नमः ओम महाधीराय नमः ओम महाभोगिने नमः ओम महाप्रभवे नमः ओम महावीराय नमः ओम महातुष्टये नमः ओम महापुष्टये नमः ओम महागुणाय नमः ओम महादेवाय नमः ओम महाभागवे नमः ओम महाधर्माय नमः ओम महेश्वराय नमः ओम समीपगाय नमः ओम दूरगामिने नमः ओम स्वर्गमार्गनिरर्गलाय नमः ओम नगाय नमः ओम नगधराय नमः ओम नागाय नमः ओम नागेशाय नमः ओम नागपालकाय नमः ओम हिरण्मयाय नमः ओम स्वर्णरेतसे नमः ओम हिरण्याक्षिषे नमः ओम हिरण्यदाय नमः ओम गुणगण्याय नमः ओम शरण्याय नमः ओम पुण्यकीर्तये नमः ओम पुराणगाय नमः ओम जन्याभृते नमः ओम जनधनद्धाय नमः ओम दिव्यपञ्चायुधाय नमः ओम वशिने नमः ओम दौर्जन्यभङ्गाय नमः ओम पर्जन्याय नमः ओम सौजन्यनिलयाय नमः ओम अलयाय नमः ओम जलन्धरान्तकाय नमः ओम भस्मदैत्यनाशिने नमः ओम महामनसे नमः ओम श्रेष्ठाय नमः ओम श्रविष्ठाय नमः ओम द्रागिष्ठाय नमः ओम गरिष्ठाय नमः ओम गरुडध्वजाय नमः ओम ज्येष्ठाय नमः ओम दृढिष्ठाय नमः ओम वर्चिष्ठाय नमः ओम द्राघीयसे नमः ओम प्रणवाय नमः ओम फणिने नमः ओम संप्रदायकराय नमः ओम स्वामिने नमः ओम सुरेशाय नमः ओम माधवाय नमः ओम मधवे नमः ओम निन्निमेषाय नमः ओम विधये नमः ओम वेधसे नमः ओम बलवते नमः ओम जीवनाय नमः ओम बलिने नमः ओम स्मर्त्रे नमः ओम श्रोत्रे नमः ओम विकर्त्रे नमः ओम ध्यात्रे नमः ओम नेत्रे नमः ओम समाय नमः ओम असमाय नमः ओम होत्रे नमः ओम पोत्रे नमः ओम महावक्त्रे नमः ओम रन्त्रे नमः ओम मन्त्रे नमः ओम कलान्तकाय नमः ओम दात्रे नमः ओम ग्राहयित्रे नमः ओम मात्रे नमः ओम नियन्त्रे नमः ओम अनन्तवैभवाय नमः ओम गोप्त्रे नमः ओम गोपयित्रे नमः ओम हन्त्रे नमः ओम धर्मजागरित्रे नमः ओम धवाय नमः ओम कर्त्रे नमः ओम क्षेत्रकराय नमः। ओम क्षेत्रप्रदाय नमः। ओम क्षेत्रज्ञाय नमः। ओम आत्मविदे नमः। ओम क्षेत्रिणे नमः। ओम क्षेत्रकराय नमः। ओम क्षेत्रप्रियाय नमः। ओम क्षेमकराय नमः। ओम मरुते नमः। ओम भक्तिप्रदाय नमः। ओम मुक्तिदाय नमः। ओम शक्तिदाय नमः। ओम युक्तिदायकाय नमः। ओम शक्तियुजय नमः। ओम मौक्तिकस्रग्विणे नमः। ओम सूक्तये नमः। ओम आम्नाय सूक्तिकाय नमः। ओम धनंजयाय नमः। ओम धनाध्यक्षाय नमः। ओम धनिकाय नमः। ओम धनदाधिपाय नमः। ओम महाधनाय नमः। ओम महामानिने नमः। ओम दुर्योधन विमानिताय नमः। ओम रत्नाकराय नमः। ओम रत्नरोचिषे नमः। ओम रत्नगर्भाश्रयाय नमः। ओम शुचये नमः। ओम रत्नसाणुनिधये नमः। ओम मौलिरत्नभासे नमः। ओम रत्नकङ्कणाय नमः। ओम अन्तर्लक्षाय नमः। ओम अन्तरभ्यासिने नमः। ओम अन्तर्ध्येयाय नमः। ओम जितासनाय नमः। ओम अन्तरङ्गाय नमः। ओम दयावते नमः। ओम अन्तर्मायाय नमः। ओम महार्णवाय नमः। ओम सरसाय नमः। ओम सिद्धरसिकाय नमः। ओम सिद्धये नमः। ओम साध्याय नमः। ओम सदागदये नमः। ओम आयुप्रदाय नमः। ओम महायुष्मते नमः। ओम अर्चिष्मते नमः। ओम ओषधीपतये नमः। ओम अष्टश्रिये नमः। ओम अष्टभागाय नमः। ओम अष्टकगुव्याप्तयशसे नमः। ओम वृतिने नमः। ओम अष्टापदाय नमः। ओम स्वर्णाभाय नमः। ओम अष्टमूर्तये नमः। ओम त्रिमूर्तिमते नमः। ओम अस्वप्नाय नमः। ओम स्वप्नगाय नमः। ओम स्वप्नाय नमः। ओम सुस्वप्नफलदायकाय नमः। ओम दुःस्वप्नध्वंसकाय नमः। ओम दुस्तदुन्निमित्ताय नमः। ओम शिवंकराय नमः। ओम सुवर्णवर्णाय नमः। ओम संभाव्याय नमः। ओम वन्निताय नमः। ओम वर्णसम्मुखाय नमः। ओम सुवर्णमुखरीतीरशिवाध्यातपदाम्बुजाय नमः। ओम दाक्षायिनीवचस्तुष्ट्याय नमः। ओम दुर्वासो दृष्टिगोचराय नमः। ओम अम्बरीषप्रदप्रीताय नमः। ओम महाकृतिविभञ्जनाय नमः। ओम महाभिचारकध्वंसिने नमः। ओम कालसर्पभयान्तकाय नमः। ओम सुदर्शनाय नमः। ओम कालमेघश्यामलाय नमः। ओम श्रीमन्त्रभाविताय नमः। ओम हेमाम्बुजधरस्नायिने नमः। ओम श्रीमनोभाविताकृतये नमः। ओम श्रीप्रदत्ताम्बुजस्रग्विणे नमः। ओम श्रीकेलये नमः। ओम श्रीनिधये नमः। ओम भवाय नमः। ओम श्रीप्रदाय नमः। ओम वामनाय नमः। ओम लक्ष्मीनायकाय नमः। ओम चतुर्भुजाय नमः। ओम संतृप्ताय नमः। ओम तर्पिताय नमः। ओम तीर्थस्नातृसौख्यप्रदर्शकाय नमः। ओम अगस्त्यस्तुतिसंहृष्टाय नमः। ओम दर्शिदाव्यक्तभावनाय नमः। ओम कपिलार्चिषे नमः। ओम कपिलवते नमः। ओम सुस्नाताघविपाटनाय नमः। ओम वृषाकपगे नमः। ओम कपिस्वामि मनोन्दस्थितविग्रहाय नमः। ओम मणिप्रियाय नमः। ओम अर्थसंभाव्याय नमः। ओम जनलोकविधायकाय नमः। ओम मणिप्रभाय नमः। ओम मणितेजसे नमः। ओम शुभाभीष्टप्रदाय नमः। ओम यमिने नमः। ओम वरुणक्षेत्रनिलयाय नमः। ओम वरुणाय नमः। ओम वारणार्चिताय नमः। ओम वायुस्थानकृतावासाय नमः। ओम वायुगाय नमः। ओम वायुसंभृताय नमः। ओम यमान्तकाय नमः। ओम अभिजननाय नमः। ओम यमलोकनिवारणाय नमः। ओम यमिनामग्रगण्याय नमः। ओम संयमिने नमः। ओम यमभाविताय नमः। ओम इन्द्रोध्यानसमीपस्थाय नमः। ओम इन्द्रदृग्विषयाय नमः। ओम प्रभवे नमः। ओम यक्षराट्सरसीवासाय नमः। ओम अक्षयनिधिघोषकृते नमः। ओम स्वामितीर्थकृतावासाय नमः। ओम स्वामिध्येयाय नमः। ओम अधोक्षजाय नमः। ओम वराहात्यष्टतीर्थाभिषेविदाङ्घ्रिसरोरुगाय नमः। ओम पाण्डुतीर्थाभिषिक्ताङ्गाय नमः। ओम युधिष्ठिरवरप्रदाय नमः। ओम भीमान्धकरणारूढाय नमः। ओम श्वेतवागनसख्यवते नमः। ओम नकुलाभयदाय नमः। ओम मातृशकदेवाभिवन्दिताय नमः। ओम कृष्णासपद सर्वसन्धात्रे नमः। ओं कुन्तीस्तुतिरताय नमः। ओं दमिने नमः। ओं नारदादिमुनिस्तुत्याय नमः। ओं नित्यकर्मपरायणाय नमः। ओं दर्शिताव्यक्तरूपाय नमः। ओं वीणानाथप्रमोदिताय नमः। ओं षट्कोटितीर्थचर्यापदे नमः। नवतीर्थकृताश्रमाय नमः। ओं बिल्वाहामलजलस्नायिने नमः। ओं सरस्वत्यम्बुसेविताय नमः। ओं तुम्बुरूदकसंस्पर्शजनचित्ततमोपकाय नमः। ओं वत्सवामनकूर्मादितीर्थराजाय नमः। ओं पुराणभृते नमः। ओं चक्रध्ययपदाम्बुजाय नमः। ओं शङ्खपूजितपादुकाय नमः। ओं रामतीर्थविकारिणे नमः। ओं बलभद्रप्रतिष्ठिताय नमः। ओं जामदग्न्यसरस्थीर्थजलसेचनतर्पिताय नमः। ओं पापापकारिकीलालसुष्णादाघविनाशनाय नमः। ओं नभोगङ्गाभिषिक्ताय नमः। ओं नागतीर्थाभिषेकवते नमः। ओं कुमारधारातीर्थस्थाय नमः। ओं वटवेशाय नमः। ओं सुमेखलाय नमः। ओं वृद्धस्य सुकुमारत्वप्रदाय नमः। ओं सौन्दर्यवते नमः। ओं सुखिने नमः। ओं प्रियं वदाय नमः। ओं महाकुक्षये नमः। ओं इक्ष्वाकुकुलनन्दनाय नमः। ओं नीलगोक्षीरधरापुवे नमः। ओं वराहाचलनायकाय नमः। ओं भरद्वाजप्रतिष्ठावते नमः। ओं बृहस्पतिविभाविताय नमः। ओं अञ्जनाकृतपूजावदे नमः। ओं आञ्जनेयकरार्चिताय नमः। ओं अञ्जनाद्रिनिवासाय नमः। ओं मुञ्जकेशाय नमः। ओं पुरन्दराय नमः। ओं किन्नरद्वयसम्बन्धिबन्धमोक्षप्रदायकाय नमः। ओं वैखानसमकारम्भाय नमः। ओं वृषाचलाय नमः। ओं वृषकाय प्रभेत्रे नमः। ओं क्रीडनाचारसम्भ्रमाय नमः। ओं संवर्षलेयविन्यस्तराज्याय नमः। ओं नारायणप्रियाय नमः। ओं दुर्मेधोभञ्जकाय नमः। ओं प्राज्ञाय नमः। ओं ब्रह्मोत्सवमकोत्सुकाय नमः। ओं भद्रासुरशिरक्षेत्रे नमः। ओं भद्रक्षेत्रिणे नमः। ओं सुभद्रवते नमः। ओं मृगयाक्षीणसन्नागाय नमः। ओं शङ्कराजन्यतुष्टिताय नमः। ओं स्थाणुस्ताय नमः। ओं वैनतेयाङ्गभाविताय नमः। ओं अशरीरवते नमः। ओं भोगेन्द्रभोगसंस्थानाय नमः। ओं ब्रह्मादिगणसेविताय नमः। ओं सहस्रार्कच्छडाभास्वद्विमानान्दस्थिताय नमः। ओं गुणिने नमः। ओं विश्वक्सेनकृतस्तोत्राय नमः। ओं सनातनपरिव्रताय नमः। ओं जाह्नव्यादिनदीसेव्याय नमः। ओं सुरेशात्यभिवन्दिताय नमः। ओं सुराङ्गणानित्यपराय नमः। ओं गन्धर्वोद्गायनप्रियाय नमः। ओं राकेन्दुसङ्गासननखाय नमः। ओं कोमलाङ्घ्रितरोरुगाय नमः। ओं कच्छपप्रपदाय नमः। ओं कुन्दगुल्फकाय नमः। ओं स्वच्छकूर्पराय नमः। ओं मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेखलाय नमः। ओं प्रोल्लसच्चुरिका भास्वत्कटिदेशाय नमः। ओं शुभङ्कराय नमः। ओं अनन्तपद्मजस्थाननाभये नमः। ओं मौक्तिकमालिकाय नमः। ओं मन्दारचाम्पेयमालिने नमः। ओं रत्नाभरणसंवृताय नमः। ओं लम्बयज्ञोपवीतिने नमः। ओं चन्द्रश्रीखण्डलेपवते नमः। ओं वरदाय नमः। ओं अभयदाय नमः। ओं चक्रिणे नमः। ओं शङ्खिने नमः। ओं कौस्तुभदीप्तिमते नमः। ओं श्रीवत्साङ्गितवक्षस्काय नमः। ओं लक्ष्मीसंसृतहृत्तटाय नमः। ओं नीलोत्पलनिभागाराय नमः। ओं शोणाम्भोजसमाननाय नमः। ओं कोटिमन्मथलावण्याय नमः। ओं चन्द्रिकास्मितपूरिताय नमः। ओं स्वधास्वच्छोर्ध्वपुण्ड्राय नमः। ओं कस्तूरीतलकाञ्चिताय नमः। ओं पुण्डरीकेक्षणाय नमः। ओं स्वच्छाय नमः। ओं मौलिशोभाविराजिताय नमः। ओं पद्महस्ताय नमः। ओं पद्मनाभाय नमः। ओं सोममण्डलगाय नमः। ओं बुधाय नमः। ओं मणिमण्डलगाय नमः। ओं सूर्याय नमः। ओं सूर्यमण्डलसंस्थिताय नमः। ஓம் ஸ்ரீபதகே நம ஓம் பூமிஜானகே நம ஓம் விமலாத்யபிசம்பிரதாய நம ஓம் ஜகத்குடும்பஜனித்ரே நம ஓம் ரக்ஷகாய நம ஓம் காமிதப்பிரதாய நம ஓம் அவஸ்தாத்ரயயந்திரே நம ஓம் விஸ்வதேஜஸ்வரூபவதே நம ஓம் ஜப்தகே நம ஓம் ஜேயாய நம ஓம் ஞானகம்யாய நம ஓம் ஞானாதீதாய நம ஓம் சுராதிகாய நம ஓம் பிரம்மாண்டாந்தர்பகிர்வியாப்தாய நம ஓம் வெங்கடாத்ரிகதாதராய நம ஓம் லக்ஷ்மீ வெங்கடேஷார்ப்பணமஸ்து. ஓம் ஸ்ரீயை நம ஓம் லோகதாத்ரே நம ஓம் பிரமமாத்ரே நம ஓம் பத்மநேத்ராயை நம ஓம் பத்மமுఖ్యై நம ஓம் பிரசன்னமுக பத்மாயை நம ஓம் பத்மகாந்தே நம ஓம் பில்வவனஸ்தாயை நம ஓம் விஷ்ணுபத்னியே நம ஓம் விசித்திரக்ஷோபதாரிணே நம ஓம் பிருத்துஸ்ரோண்யே நம ஓம் பக்வபில்வபலாபினதுங்கஸ்தன்யே நம ஓம் சுரக்தபத்மபத்ராபகரபாததலாயை நம ஓம் சுபாகே நம ஓம் சுரத்னாங்கதகேயூரகாஞ்சீ நூபுரசோபிதாயை நம ஓம் யக்ஷகர்த்தமதன்லிப்த சர்வாங்காயை நம ஓம் கடகோஜ்வலாயை நம ஓம் மாங்கல்யாபரணைச்சித்ரைர்முக்தாஹாரேர்விபூஷிதாயை நம ஓம் தாடங்கைரவதம்சைச்ச சோபமானமுகாம்புஜாயை நம ஓம் பத்மஹஸ்தாயை நம ஓம் ஹரிவல்லபாயை நம ஓம் ரிகயுஸ்ஸாமரூபாயை நம ஓம் வித்யாயை நம ஓம் அபியுஜாயை நம ஓம் ஸ்ரீ மகாலட்சுமியை நம ஓம் பத்மாவத்யை நம ஓம் ஸ்ரீம் ஸ்ரீம் ஸ்ரீகை நம. स्वस्ति मंत्रार्थाः सत्याः सफलाः भवन्तो महान्तो स्वस्ति अखिलाण्डं पूर्णाराधनं भूयादि भवन्तो महोत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवाः हर हर अभिवृत्ताः भूयादि भवन्तो महान्तो गृह्णन्तो आराधनामार्चनेन भगवान् सर्वात्मकः प्रीतः सुप्रसन्नो वरदो भूत्वा काश्यपगोत्रोद्भवस्य वेणुगोपालाचार्यश्रमणः कुटुम्बक्षेमस्थैर्विजयवीर्यायुरारोग्यैश्वर्याभिवृद्धिरस्तु। सर्वे जनाः सुखिनो भवन्तु, समस्त सन्मङ्गलानि भवन्तु, सत्यायताशिषः सकलकल्याणसमर्थिरस्तु।